कस्माच्च तेन न मेरन्महात्मन्। गरीयसे ब्रह्मणोऽप्यादिकर्त्रे अनन्तदेवेश जगन्निवास। त्वमक्षरं सदसत्तत्परं यत्। कस्मात् च ते न मेरन् महात्मन् गरीयसे ब्रह्मणः अपि आदिकर्त्रे अनंत देवेश जगत् निवास त्वम् अक्षरं सत् असत् तत् परं यत्। कस्माच्च तेन न मेरन् महात्मन्। कस्माच्च तेन न मेरन् महात्मन्। गरीयसे ब्रह्मणोऽप्यादिकर्त्रे। गरीयसे ब्रह्मणोऽप्यादिकर्त्रे। अनन्तदेवेश जगन्निवास। अनन्तदेवेश जगन्निवास। त्वमक्षरं सदसत्तत्परं यत्। त्वमक्षरं सदसत्तत्परं यत्। कस्माच्च तेन न मेरन् महात्मन् गरीयसे ब्रह्मणोऽप्यादिकर्त्रे। कस्माच्च तेन न मेरन् महात्मन् गरीयसे ब्रह्मणोऽप्यादिकर्त्रे। अनन्तदेवेश जगन्निवास त्वमक्षरं सदसत्तत्परं यत्। अनन्तदेवेश जगन्निवास त्वमक्षरं सदसत्तत्परं यत्। कस्माच्च तेन न मेरन् महात्मन् गरीयसे ब्रह्मणोऽप्यादिकर्त्रे। अनन्तदेवेश जगन्निवास त्वमक्षरं सदसत्तत्परं यत्। कस्माच्च तेन न मेरन् महात्मन् गरीयसे ब्रह्मणोऽप्यादिकर्त्रे। अनन्तदेवेश जगन्निवास त्वमक्षरं सदसत्तत्परं यत्।